श्रीसूर्यकवचस्तोत्रम्। ॐ अस्य श्रीसूर्यकवचस्य ब्रह्मा ऋषिः, अनुष्टुप् छन्दः, श्रीसूर्यो देवता, आरोग्य च विजयप्राप्त्यर्थम् अहं पुत्रो श्री पौत्रो श्री गोत्रे जन्मौ श्रीसूर्यकवचपाठे विनियोगः। ॐ जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधिते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धौ प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः। नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वशगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभम्। शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। जपाकुसुम सङ्कासं काश्यपेयं महाद्युतिं ध्वान्तारिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरम्। याज्ञवल्क्य उवाच शृणुष्व मुनिशार्दूलं सूर्यस्य कवचं शुभं शरीरारोग्यदं दिव्यं सर्वसौभाग्यदायकम्। दैदीप्यमानं मुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रकिरणं स्तोत्रमेतदुदीरयेत्। शिरो मे भास्करः पातु ललाटे मे मितधुतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः। घ्राणं धर्मघिणी पातु वदनं वेदवाहनः। जिह्वां मे मानन्दः पातु कण्ठं मे सुरवन्दितः। स्कन्धो प्रभाकरं पातु वक्षः पातु जनप्रियः। पातु पादौ द्वादशात्मा सर्वाङ्गं सकलेश्वरः। सूर्यरक्षात्मकं स्तोत्रं लिखित्वा भूर्जपत्रके ददाति यः करे तस्य वसगः सर्वसिद्धयः। सुस्नातो यो जपेत् सम्यक् योधीते स्वस्थमानसः। सरोगमुक्तो दीर्घायु सुखं पुष्टिं च विन्दति। श्रीमाध्याज्ञवल्क्यमुनिविरचितं सूर्यकवचस्तोत्रं श्रीसूर्यार्पणमस्तु। ॐ श्रीसूर्याय नमः।